श्रीकाञ्चितेससि सिरीकृतिचा करुका एकाम्रनाथतरुणी करुणावलोका मादचयन्ति मम ममताक्र मोक्षणान् शिक्षणदक्षिणानि कामाक्षि कल्पितजगत्रियदक्षणानि त्वत्विक्षणानि वरदान विचक्षणानि आलङ्गतन्त्रविति दर्शित आनन्द मन्दपरिघूणित मन्दराणां तारल्यमतवताडित कण्यसीनां कामाक्षि केलतिकटाक्षनिरीक्षणानां कल्लोलितेन करुणारसते ृध स्मितेन मामञ्चितेन तव किञ्चिन कुञ्चितेन कामाक्षितेन सिसिरी कुरु वीक्षितेन साहाय्यकं गतवती मन्दस्मितस्य परितोषित भीमचेता कामाक्षि पाण्डव च मुरिव तावकीना चलति हन्तकटाक्षलक्ष्मी हस्तं क्षणा नयतु मे परितापसूर्यम् आनन्दचन्द्रमसमानयतां प्रकाशं कालान्धकारसुषुमां कलयदिगन्ति कामाक्षि कोमलकटाक्षनिसागमस्ति टैकमोक्तिकरु का चाङ्कुर्दन्तकान्तिः कारुण्यहस्तिपसि कामणि दाधिरुदः उन्मूलयत् वशुभपादपमस्मदीयं काम ितावककटाक्षमतङ्गजेन्द्रः छायाभरेण जगतां परितापहारी ताटङ्करत्नमणितल्लच पल्लवस्री कारुण्यनाम विकिरन् मकरन्द्रजा क्षिराजति कटाक्षसुरुद्रमस्ते सूर्यासय प्रणयिनि मणिकुण्डलां स्युः लौहित्यकोकनथका नन माननीया यान्ति तव स्मरहरा नन कान्ति कामाक्षीराचतिकटाक्षकलिङ्गकन्या प्राप्नोतियं सुकृतिनं तव पक्षपाता कामाक्षिवीक्षणविलासकला पुरन्धी स चस्तमेव किल मुक्तिव दूर्विणीति तस्मानितान्तमनयोरिदमयिकमध्यं यान्ति सदैव मरुतामनुकोलभां ब्रूवल्लिसेक्रधनुरुल्लसिता रसार्ध कामाक्षि कौतुकतरङ्गितनीलकण्ठ तव भाति कटाक्षमाला गङ्गाम्बसि स्मितमये तपनात्मजीवा गङ्गाधरोरसि नवोत्पल मालिकेन पत्रप्रभासरसि शैवलमण्डले कटाक्ष रुचि कटाक्षुरुचिचति संस्कारत किमपि कन्दलितान् सज्ञा केतारसीनिसुधियामुपभोगयोग्या कल्याणसूक्तिलहरी कलया कामाक्षि कन्दलयतु त्वदपाङ्गमेगः चाञ्चल्यमेव नियतं कलयन् प्रकृत्या मानिन्यभूसृतिपथाक्रमजागरुकः कैवल्यमेव किं कल्पयते नतानां कामाक्षि चित्रमपि ते करुणाकटाक्षः सङ्गीवने जननि चोतसिलेमुखस्य सम्मोहने ससिकिशोकरकसेकरस्य संस्तं भले च ममताग्र चेष्टितास्या कामाक्षिवीक्षणकला परमौषधन्ति कामत्रुः हृदय यन्त्रेण जा मेखला ते आसे भजतां झुटिति स्वगीयं सम्पर्क एव विधुनोति समस्तबन्धान् नीलोऽपि रागमदिकं जनयन् पुरारी लो लो विभक्तिमधिकां दृढयन्नराणां वृत्रोऽपि देवि नमतां समतां पितन् कामाक्षि नृत्यतु मयि त्वदपाङ्गपातः कुम्पीकरोतु विपतं भम ब्रू चापाञ्जितश्रितविदेह भवानुरागः रेक्षोपकारमनिषं जनयञ्जिगत्या कामाक्षीराम इव ते करुणाकटः श्रीकामकोटिशिवलोचन शोषित शृङ्गारबीजविभवस्य पुनःप्ररोहि प्रेमाम्बसात्रमचिराप्रचुरेण सङ्के केदारमम्ब तव केवलदृष्टिपाताम् माहात्म्यसेवधिरसौ तव दुर्विलङ्घ्या संसारविन्द्यगिरिकुन्दनकेलिचञ्चुः धैर्या बुदिं पशुपते चुलुकीकरोति कुम्भजन्मा, ोषवशिशिरा स्फुटदं पलश्री मैत्री विसर्गमधुरा कृततारकाप्ती कामाक्षिस्रितवती ज्यो स्नायते भगवति त्वदपाङ्गमाला अम्ब स्मरप्रतिभटस्य वपुरर्मनोग्नः अम्बोचकाननमि वृ चुंभति सदैव सपक्षपात कामाक्षी कोमल रुचि स्वतपांग माला केश प्रभा पटलनि लवितान्य जाले कामाक्षी कुंडल मणिच विधि पशुभी शिङ्के कटाक्षरुचिरङ्गतले कृपाख्या शैलूषिकी नटति शङ्करवल्लभेते अत्यन्तशीतलमतंत्रयतु क्षणार्थम् अस्तो कवि नन्दविलासकन्धम् अल्पस्मितादृतमपार कृपा प्रवाः मक्षिप्ररोहमरिकान्मयि कामकोटि मन्दाक्षरा श्रीमंदरतरादांगद आरूग्य मंदमति कौतुकशाली चिक्षु आनंदमे मुहुर्त साम त्रिपुरसुंदरी हर्य रङ्गं विहारसरसि करुणाप्रवाहः दासाश्च वासवमुखाः परिपालनीयम् कामाक्षि विश्वमपि वीक्षण भूपृतस्ति वाीश्वरी सहचरी नियमे न लक्ष्मी वशकरी भुवनानि एवं रूपं त्रिलोकनयनामृतमं पतेषां कामाक्षि वीक्षण पारतम् माहेश्वरं झटति मानस मीनमम्बा कामाक्षिधैर्यजलधौ सुतरां निमग्नम् जालेन शृङ्गलयति त्वपाङ्गनाम्ना विस्तारितेन विषमायुध ौ उन्मजभोधकमलाकर मम्बजाढ्यम् स्तम्भीरमं मम मनो विपिने भ्रमन्तं कुटीकुरश्वतरसा कुटिलाग्र

धूरं पलायत् मोहं भृगीकुलं कामाक्षिसत्वरमनुग्रः केसरीन्द्रः स्नेहात्रितां विधिलतोत्पल कान्तिचोरा जेतारमेव जगदीश्वरी जेतु कामह मानोदतो मकरकेतु रसौ दुनीति कामाक्षि तावकटाक्षकृपाणवै श्रोती व्रजन्नपि सदा सरणलिम्बुनि कामाक्षि सन्ततमपि स्मृतिमार्प्य गामि कौटिल्यमं वकदमस्तिरतां चौर्यं च पङ्कजरुचां त्वदपाङ्गपातः नित्यं श्रुतेः परिचितौ यतमानमेना नीलोत्पलं निजसमीपरिपासलोलम् प्रीत्यैव वीक्षण देसिकेन्द्रः कामाक्षि किं ऋतव कालिमसप् भ्रान्त्वामुः स्तकितस्मितफेनशो कामाक्षिवत्ररुचि सञ्जय आनन्दति लक्ष्मी आलप्य देवि तव मन्दमपाङ्गसेतुं श्यामा तव त्रिपुरसुन्दरि लोचनस्त्री कामाक्षि कन्दलितमेतुरतार कान्तिः ज्योत्स्नवती स्मितरुचापि कथम् तनोऽपि स्पर्धामहो कुवलयैश्च तथा च गोरै कालाञ्जनं च तव देवि निरीक्षणं च कामाक्षि साम्यसरिणं समुपैति कान्त्या निशेषनेत्रसुलभं जगतीषु पूर्वम् अन्यत्रिनेत्रसुलभं तु हि ना धूमाकुरो मकरकेतन पावकस्या कामाक्षिनेत्ररुचिनि लेमचातुरीते अत्यन्तमद्भुतमिधं नयनत्रयस्या हसोदयं जनयते हरिणाकमौ रं मले स समये तव वीक्षणस्या कामाक्षिबूकमपि वीक्षणमातृनम्रग्रता सकलोकसभक्षमे वा कीर्ति